अथ सन्निवेशपद्धतिः। अणोरणीयसीं विष्णोर्महतोऽपि महीयसीं प्रपद्ये पादुकां नित्यं तत्पदेनैव संमिताम्। अणोरणीयसीं विष्णोर्महतोऽपि महीयसीं प्रपद्ये पादुकां नित्यं तत्पदेनैव संमिताम्। प्रतितिष्ठति पादसंमितायां त्वयि नित्यं मणिपादुके मुकुन्दः। इतरे तु परिच्छदास्तयेते विभवव्यञ्जनहेतवो भवन्ति। तव रङ्गनरेन्द्रपादरक्षे प्रकृतिः सन्नपि भक्तिपारतन्त्र्यात् भवतीं वहतीव पन्नगेन्द्रः प्रतितस्वस्तिकलक्षणैः शिरोभिः। परस्य पुंसः पदसन्निवेशान् प्रयुञ्जते भावितपञ्चरात्राः। अघप्रदीपानपदिश्य पुण्ड्रान् अङ्गेषु रङ्गेशय पादुके त्वां विमृश्य रङ्गेन्द्रपतिं वरायाः श्रुते स्थितां मूर्धनि पादुके त्वां बध्नन्ति वृद्धाः समये वधूनां त्वन्मुद्रितान्याभरणानि मौलौ। वहन्ति रङ्गेश्वरपादरक्षे दीर्घायुषां दर्शितभक्तिबन्धाः आशाधिपानामवरोधनार्यः त्वन्मुद्रिकां मङ्गलहेमसूत्रैः। वहन्ति रङ्गेश्वरपादरक्षे दीर्घायुषां दर्शितभक्तिबन्धाः आशाधिपानामवरोधनार्यः त्वन्मुद्रिकां मङ्गलहेमसूत्रैः। व्यूहक्रमेण प्रतितारमग्रे सन्दर्शयन्ति मणिपादुके त्वां पातुं त्रिलोकीं पदपद्मभाजं सौदर्शनीं शक्तिमवैमि शौरेः। बद्धासिका कनकपङ्कजकर्णिकायां मध्ये कृशा मुररिपोर्मणिपादुके त्वं सन्दृश्यसे सरसिजासनया गृहीतं रूपान्तरं किमपि रङ्गविहारयोग्यम्। मानोचितस्य मदधीनजनस्य नित्यं मा बूधत कृपणतेति विचिन्तयन्त्या बन्दीकृतं ध्रुवमवै विवलग्नदेशे काश्यं त्वया कमललोचनपादरक्षे। मध्ये कृशामुभयत प्रतिपन्नवृद्धिं मन्ये समीक्ष्य भवती मणिपादरक्षे। नित्यं मुकुन्दपदसङ्गमविप्रयोगौ निश्चिन्वते कृतधियः सुखदुःखकाष्ठां रङ्गेशितुश्चरणपङ्कजयोर्भजन्ति रक्षाप्रसाधनविकल्पसहामवस्थां। मान्याकृतिर्निविशसे मणिपादरक्षे मध्ये परिच्छदविभूषणवर्गयोस्त्वम् अङ्गान्तरेषु निहितान्यखिलानि कामं पर्यायकल्पनसहानि विभूषणानि। नित्यं मुकुन्दपदपद्मतलानुरूपं नैपथ्यमम्ब भवति नयनाभिरामम्। ये नाम भक्तिनियतैस्तव सन्निवेशं निर्विश्य नेत्रयुगलैर्न भजन्ति तृप्तिं। कालक्रमेण कमलेक्षणपादरक्षे प्रायेण ते परिणमन्ति सहस्रनेत्राः। पदमप्रमाणमिति वादिनां मतं मधुजित्पदे महतिमास्मबूधिति। व्युदपादितस्य चरणावनि त्वया निगमात्मनस्तव समप्रमाणता। अप्रभूतमभवज्जगत्त्रयं यस्य मातुमुदितस्य पादुके अप्रमेयममितस्य तत्पदं नित्यमेव ननु संमितं त्वया। आलवालमिव भाति पादुके पादपस्य भवती मधुद्विषः यत्समीपविनतस्य शूलिनः सारिणी भवति मौलिनिम्नगा। मोदमानमुनिबृन्दषट्पदा भाति मुक्तिमकरन्दवर्षिणी कापि रङ्गनृपतेः पदाम्बुजे कर्णिका कनकपादुकामयी। युगपदनुविधास्यन् यौवतं तुल्यरागं यदुपतिरधिचक्रे यावतो रूपभेदान् तदिदमतिविकल्पं बिभ्रति सन्निवेशं तव खलु पदरक्षे तावती मूर्तिरासीत्। तत्तद्वृत्तेरनुगुणतया वामनीं व्यापिनीं वा
प्राप्ते रङ्गप्रथितविभवे भूमिकां सूत्रधारे मन्ये विश्वस्थितिमयमहानाटिकां नेतुकामा नानासंस्था भवति पादुके नर्तकीव माने परं समाने प्रत्यक्षेणागमेनापि हरिचरणस्य तवापि तु वैमश्यं रक्ष्य रक्षकत्वाभ्याम् माने परं समाने प्रत्यक्षेणागमेनापि हरिचरणस्य तवापि तु वैषम्यं रक्ष्य रक्षकत्वाभ्याम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे सन्निवेशपद्धतेः 25